பதி ஸ்ரீமீதை பதினாறாம் அத்தியாயம் தைவசுர சம்பத் யோகம் श्रीभगवान् वाचा अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमच्च यज्ञ च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागसान्तिरपेशुणं दयाभूतेष्वलो माधवं शरीरचापलं तेजक्षमातृतिक्सौ च मत्रोहानाधिमानिता भवन्ति सम्पदं दैवीमपिजादस्य भारत दम्भो दर्बोभिमानच्च क्रोधपारुष्यमेव च अज्ञानच्चापिता तस्य पार्थसम्पदमासुरीं दैवीसम्पद्विमोक्षाय निबन्तायासुरीमता मासुसत्सम्पदन्तीमपिजातोसी पाण्डव దైవ దైవో త్వభూదసర్గోల్ోకేస్ దైవసురసద్్రోక్త ఆసురం పార్థమి శృణు ప్రవృత్తించవృత్తి జనాన विदुरासुराः न ना शोचं नापि साचारो न ना सत्यं तेषु विद्यते असत्यमप्रदिष्टं ते जगदाहुरनिश् नीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकं एदां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन् युत्रकर्मा युक्रकर्माणक्षयाय जगतोहिताः काममाश्रित्य दुष्पूरं तम्पमानमाद् मदान्विताः मोघात् गृहीत्वा सक्राहान् प्रवर्तन्ते सुचीव्रताः सिन्ताम् अपरिमेयान् च प्रलयान् तामुभाश्रिताः कामोपभोगपरमा येदावतिनिश्चिताः आसाभाससदैभताः कामक्रोधपरायणाः ईगन्ते कामभोग மன்னாசிய மையம் பிரியே மனோர்தி மீ பயனம் அசோ மைய ஹதத் சோர்ஷேஜா பரானப்ப ईश्वरोऽमहं भोगि सिद्धोऽगं फलवांसुही आट्योऽपि जनवानस्मि कोण्योऽस्ति चत्रुसोम्यं यक्षे दास्यामि मोदिष्य इत्यज्ञानमोहिताः अनेन मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविदस्तप्ता तनमानमदान्विताः यजन्ते नाम यज्ञैस्ते तम्बेनाविधिपूर्वकम् अहङ्कारं फलं दर्भं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रत्विशन् प्रत्विश प्रत्विशन्तोऽप्यसूयताः दा तानहं द्विषितक्रूरान् संसारेषु न राधमान् शिवां यजस्रमशुभा नासुरीष्वेव योनिषु आसुरीं योनि मापन्ना मोटा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय या, ततो यान्त्यतमा त्रिविधं नरकस्येतं द्वारं नाचनमात्मनः कामक्रोधस्तथालोपस्तस्मादेतत्त्रयं त्यजेत् ये देविमुक्तः कौन्तेय तमोत्वारैस्त्रिभिर्नरः आसरत्यात्मनः श्रेयस्ततो याति पराङ्गतिं यत्शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिं मवाप्नोति न सुखं न पराङ्गतिं तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि यदि श्रीमद्भगवद्गीता ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्वत्विभागयोगो नाम षोडशोऽध्यायः